ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। वयं गतपाठे यद्यत् पठितवन्तः तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितप्रकरणं पठन्तः स्मः। तद्धितप्रकरणे अपि अपत्याधिकारप्रकरणे वयं स्मः। अस्य अपत्याधिकारप्रकरणस्य त्रयोविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् त्रयोविंशे पाठे अस्माभिः यद्यत् पठितं तत् स्मर्यते। तत्र सर्वादौ मातुऋतुसङ्ख्यासम्भद्रपूर्वायाः इत्यत्र संख्या इति किं, सौमात्रः, शुभ्रादित्वा द्वैमात्रेयः इति सौमात्रः इति एकं प्रत्युदाहरणं पठितं, किञ्च द्वैमात्रेयः इति विशिष्टः प्रयोगः कश्चन अस्माभिः ज्ञातः पठितः। ततः परं सूत्रं पठितं कन्यायाः कनीन च इति। कन्यायाः अपत्यमित्यस्मिन् अर्थे अण इति प्रत्ययः भवति। अपि च कन्या इति शब्दस्य स्थाने कनीन इति सर्वादेशः भवति इति पठित्वा कानीनः इति उदाहरणम् अस्माभिः साधितम्। अनूढायाः एव अपत्यम् इति च विशिष्टः कश्चन अर्थः कानीन शब्दस्य अस्माभिः ज्ञातः। ततः परं मातुऋतुसङ्ख्यासम्भद्रपूर्वायाः इति उदाहरणं तत्र नैव इति सूत्रं नैव क्षन्तव्यः। अग्रिमं सूत्रं विकरणशृङ्गच्छकलाद्वत्सभरद्वाजात्रिषु इति सूत्रम् अग्रिमं पठितं। तत्र वत्सभरद्वाजात्रिवंश्येषु वाच्येषु विकरणशृङ्गच्छगलेभ्यः अण प्रत्ययः तत्र अपत्यार्थे भवति इति विशिष्टः अर्थः कश्चन अस्माभिः लक्षितः, दृष्टः, उदाहरणानि दृष्टानि च। वैकरणः, शृङ्गः, छागलः इत्यादीनि उदाहरणानि दृष्टानि। अर्थान्तरे तु भिन्नानि उदाहरणानि अपि दृष्टानि। ततः पीलायावा इति सूत्रं पठितं। तन्नामिकाणं बाधित्वा द्व्यचः इति ढकि प्राप्ते पक्षे अण विधीयते इति तस्य अर्थः। पीलायाः अपत्यं पैलोऽपि भवति पैलेयोऽपि भवति इति विकल्पेन रूपद्वयं लब्धम्। ततः परं ढक्चमण्डूकात् इति सूत्रान्तरं पठितं। तत्र चात् अण अपि आगच्छति ढक्सहितः। अतः त्रीणि रूपाणि भवन्ति। पक्षे इयं प्रत्ययोऽपि भवति। अतः माण्डूकेयः, माण्डूकः, माण्डूकिः इति रूपत्रयं सिद्ध्यति इति। ततः परम् अस्माभिः सूत्रं पठितं स्त्रीभ्यो ढक् इति। स्त्रीभ्यो ढक् इत्यत्र नाम स्त्रीप्रत्ययान्तेभ्यः शब्देभ्यः, नाम तादृशाः शब्दाः येषां शब्दानाम् अन्ते तत्र स्त्रीप्रत्ययाः भवन्ति। चातुर्थिकाः नाम चतुर्थाध्याये उक्ताः स्त्रीप्रत्ययाः अन्ते भवन्ति। तेभ्यः ढक् इति प्रत्ययः भवति। वैनतेयः इति प्रयोगः अस्माभिः साधितः। तत्रैव च विशिष्टा काचित् सिद्धान्तपरा चर्चा अपि अस्माभिः दृष्टा। नाम तत्र स्त्रीप्रत्ययान्ताः एव शब्दाः अत्र अपेक्षिताः वर्तन्ते, न तु स्त्रीलिङ्गे विद्यमानाः शब्दाः। अतः दरदः अपत्यम् इत्यस्मिन् अर्थे दारदेयः इति प्रयोगो न भवति, अपि तु दारदः इत्येव प्रयोगः भवति इति अस्माभिः तत्र पठितम्। तत्रैव इदानीं
विशिष्टाः केचन विचाराः अग्रे क्रियमाणाः वर्तन्ते। गतपाठस्य अन्ते व्याख्यायाः अन्तिमा पङ्क्तिः इत्थम् आसीत्, अत्र दरच्छब्दस्य स्त्रीलिङ्गत्वेपि स्त्रीप्रत्ययान्तत्वाभावान्न ढक् इति पङ्क्तिः पठिता। एवं खलु? ततः अग्रे इदानीम् अस्माभिः पठिष्यते। एवञ्च तत्र द्वाविंशे पाठे एतावान् विषयः पठितः। तत्र 24 पाठः इतः परम् आरब्धः भवति। समीचीनं भवतु। व्याख्याता किं कथयति स्त्रीभ्यो ढक् इत्यत्र एव। ततः अग्रिमां पङ्क्तिम् अनुसरन्तः पश्यामः। कथयति, ननु सुमित्रायाः अपत्यं सौमित्रिः। एवं खलु? सपत्न्याः अपत्यं सापत्नः इति कथं, कुतः इति चेत् ढक् प्रसङ्गात् इति। सुमित्रा टाबन्तत्वं वर्तते, अर्थात् स्त्रीप्रत्ययान्तत्वं वर्तते शब्दस्यास्य। एवं खलु? अपि च तत्र सपत्न्याः अपत्यं सापत्नः, तत्र सपत्नी ञन्तः शब्दः वर्तते, अर्थात् स्त्रीप्रत्ययान्तः शब्दः वर्तते। तर्हि सौमित्रेयः इति कुतो न, सापत्न्येयः इति कुतो न, कुतः सौमित्रिः इति प्रयोगः सुमित्रायाः अपत्यार्थे, अपि च सपत्न्याः अपत्यं सापत्नः इति कुतः? ढक् स्यात् खलु, स्त्रीभ्यो ढक् इति अस्ति एव खलु। एवं खलु? अतः आह इत्यतः आह नाम एतान् प्रयोगान् दृष्ट्वा एतादृशजिज्ञासायां जातायाम् आह कथयति, किं कथयति तत् पश्यन्तु। बाह्वादित्वात् इत्यादि इति। बाह्वादिभ्यश्च, तत्र अतञ् इत्यतः अनन्तरमेव बाह्वादिगणः अस्माभिः पठितः। बाहु इत्यादयः शब्दाः तत्र पठिताः। तेभ्यः शब्देभ्यः एते तत्र भवन्ति प्रत्ययाः इति, नाम इय इति प्रत्ययः भवति इति अस्माभिः पठितं खलु। एवं तर्हि तत्र सुमित्राशब्दः सपत्नशब्दश्च पठितः वर्तते। एवं खलु? क्व? बाह्वादिगणे। अतः बाह्वादिगणे शब्दपाठसामर्थ्यात् तत्र इय एव भवति, ढक् न भवति। बाह्वादिगणे एतत् शब्दद्वयपाठसामर्थ्यात्, एवं खलु? नैव, शब्दद्वयं तु नास्ति, अतः सापत्नः इत्यत्र इय नास्ति। मूले किमुक्तं? बाह्वादित्वात् सौमित्रिः। अयं विचारः सौमित्रिशब्दविषये एव वर्तते। कः? बाह्वादिगणाश्रयः यः वर्तते। सपत्नशब्दस्य उपचारः तु पश्चाद् वक्ष्यते, तस्य उपायः तु पश्चाद् वक्ष्यते, नाम अग्रिमया पङ्क्त्या वक्ष्यते। तर्हि बाह्वादिगणे सुमित्रा इति केवलः एक एव शब्दः पठितः। बाह्वादिगणे सुमित्रा इति शब्दः पठितः इति कृत्वा ततः अपत्यार्थे इञ एव भवति, न तु ढक् भवति इति। कुतः? तत्र शब्दपाठसामर्थ्यात्। अतः सौमित्रिः इति प्रयोगः भवति। आदिवृद्धिः आलोपः सौमित्र इ सौमित्रि सु सस्य ऋत्वे विसर्गसति सौमित्रिः इति सिद्ध्यति प्रयोगः। एवं खलु? अग्रे मूले पश्यन्तु। शिवादित्वात् सापत्नः। सापत्नशब्दः शिवादिगणे पठितः वर्तते। अतः शिवादिगणे पाठसामर्थ्यात् सापत्नः इत्यपि शब्दः भवति सिद्धः इति अत्र उक्तम्। यद्यपि सत्यं शब्दद्वयमपि इदं
शब्दद्वयमपि इदं स्त्रीप्रत्ययान्ततां भजते, तथापि तत्तद्गणे पाठसामर्थ्यात् सति स्त्रीप्रत्ययान्तत्वे अपि अत्र ढक् न भवति, परन्तु यस्मिन् यस्मिन् गणे एतत् शब्दद्वयं पठितं वर्तते तत्तद् गणीया व्यवस्था अत्र भवति। सुमित्राशब्दः तत्र बाह्वादिगणे पठितः, अतः अपत्यार्थे इयेव भवति। सपत्नीशब्दः शिवादिगणे पठितः, अतः अण इत्येव प्रत्ययः भवति। अतः सपत्न्याः अपत्यं सापत्नः इत्येव भवति, न तु सापत्न्येयः इति शङ्क्यम् इति विशिष्टयोः प्रयोगयोः काचित् व्यवस्था अत्र उक्ता। व्याख्याता किमपि सापत्नशब्दविषये कथयन्नस्ति, तत् पश्यामः किं कथयति। सापत्नशब्दे पुंवत्वं नेति प्रागेव उक्तम् इति। सापत्नशब्दे पुंवत्वं नास्ति इति पूर्वमेव उक्तम्। समासेषु सपत्नशब्दविषयम् आदाय अस्माभिः विस्तरेण चर्चा कृता आसीत् इति भवन्तः स्मरेयुः। पुंवत्वम् अत्र न भवति इति। अन्यथा सापत्नस्य अपत्यं सापत्नः इत्यपि प्रयोगः स्यात् पुल्लिङ्गे, परन्तु अत्र तु स्त्रीलिङ्गस्य चर्चा क्रियमाणा वर्तते इत्यपि अवधेयम्। परन्तु पुंवत्वं नास्ति एव, स्त्रीलिङ्गत्वमेव अस्ति इति अत्र स्फुटीकृतः विषयः। एवं किल इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं गच्छामः। तत्र अष्टाध्याय्यामपि वयं पश्यामः, यदि स्त्रीभ्यो ढक् इत्यस्मात् अनन्तरं यत् सूत्रं तदेव सूत्रम् अत्रापि वर्तते आश्रितं। तद् उक्तमेव पूर्वमेव यत् तद्धितानां विषये अष्टाध्याय्याः एव क्रमः आश्रितः वर्तते। तत्र विशिष्टां व्यवस्थां वक्तुं प्रकरणान्तरस्य सूत्राणि अपि आनीय अत्र उच्यन्ते। भवतु। एवञ्च सूत्रमस्ति अग्रे द्व्यचः इति। द्व्यचः इत्यत्र एकमेव पदं वर्तते। तच्च पदं पञ्चमीविभक्तेः एकवचनं वर्तते। द्वौ अचौ यस्मिन् सः द्व्यच्, तस्मात् द्व्यचः इति। तत्र तदेव स्त्रीभ्यो ढक् इत्यतः ढक् अनुवर्तते। समर्थानां प्रथमाद्वा प्रत्ययः परश्च इति अनुवृत्तयः सर्वाः अपि अत्र लभ्यन्ते, आयान्ति। तत्र मूले सूत्रार्थं पश्यन्तु किम् उक्तवान्। द्व्यचः स्त्रीप्रत्ययान्तात् अपत्ये ढक्, नाम तादृशं स्त्रीप्रत्ययान्तं शब्दस्वरूपम् अथवा तादृशः स्त्रीप्रत्ययान्तः शब्दः यः द्व्यच् भवति, तस्मात् द्व्यचः अत्र अपत्यार्थे ढक् प्रत्ययः भवति इति सूत्रस्य अर्थः। तत्र आदौ एव स्पष्टीकुर्वन् कथयति व्याख्याता। किं कथयति तत् पश्यन्तु। ननु स्त्रीभ्यो ढक् इत्येव सिद्धे किमर्थम् इदम् इत्यत आह। एवं खलु, द्व्यच् भवतु नाम त्व्यच् भवतु नाम एकाच् भवतु नाम स्त्रीप्रत्ययः यदि अन्ते, तर्हि स्त्रीभ्यो ढक् इत्यनेनैव खलु ढक् सिद्धः, ढगेव किल साधनीयः वा न वा। तर्हि किमर्थम् इदम् इत्य नाम एतत् सूत्रं कुतः, किमर्थम् इत्यत आह अतः कथयति। किं कथयति। तन्नामिकेति इति उपरि पश्यन्तु। तन्नामिकाणोपवादः
अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः इति खलु सूत्रं पठितम्। अतः तस्य तन्नामिकाणः अयम् अपवादो भवति इत्यर्थः। समीचीनम्। नाम सः अण् प्राप्तः भवति, तमपि सः अण् द्व्यचः स्त्रीप्रत्ययान्तात् अपि नापेक्षितः, स्तन्नामिकः स्यात् नाम सः। अतः तस्मादपि ढगेव भवतु इति तत्र अयम् अपवादत्वेन आरम्भः कृतः वर्तते। अतः उक्तं मूले तन्नामिकाणोपवादः अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः इति च सूत्रम् अस्माभिः विस्तरेण पठितमेव। समीचीनम्। अग्रे उदाहरणं प्रविशामः। दात्तेय इति नाम उदाहरणं साधनीयं। दात्तेयः कथयति अग्रे। दत्ता नाम काचिन्मानुषी, मनुष्यात् जाताः अथवा मनुष्यसमुदाये भवा काचित् वर्तते, यस्याः नाम दत्ता वर्तते। एवं किल, सा काचिन्मानुषी, तस्याः अपत्यम् इति विग्रहः इत्युच्यते। नाम दत्तायाः अपत्यं दात्तेयः इति भवति। एवं खलु, तत्र नदी अवृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः इत्यनेन अण् प्राप्यमाण आसीत्, परन्तु तमणं प्रबाध्य, तम् अणं प्रबाध्य द्व्यचः इत्यनेन ढगेव भवति इति। यतः स्त्रीभ्यो ढक् इति ढकः अपवादः, तन्नामिकः अण्, तस्यापि अणः अपवादः द्व्यचः, नाम तन्नामिकाणमपि प्रबाध्य प्रकृते ढगेव भवतु, एतदर्थं द्व्यचः इति आरम्भः कृतः इत्यर्थः। समीचीनम्। अग्रे विशिष्टा काचित् चर्चा क्रियमाणा वर्तते, उपयोगिनी च। व्याख्यातारं पश्यन्तु। ननु पृथाया अपत्यं पार्थ इति कथम्। इतिहासे पृथा काचित् स्त्री, कुन्तिभोजस्य पुत्री कुन्ती, सा, तस्याः नामान्तरं पृथा इत्यपि वर्तते। तस्याः अपत्यं पार्थः, अर्जुनः, अर्जुनस्य नाम विशेषः। यद्यपि अन्येपि तस्याः अन्येपि पुत्राः वर्तन्ते, पञ्चपुत्राः अन्येपि वर्तन्ते, 6 पुत्रेषु अयमपि वर्तते पार्थः। एवं खलु, प्रसिद्धाः पञ्चपुत्राः, विवाहात् पूर्वं तस्याः जातः कर्णः अपि प्रसिद्धः एव महापुरुषः, वीरपुरुषो वा। एवं किल। तर्हि तत्र उच्यते पृथायाः अपत्यं पार्थ इति कथम्, कुतः, का आपत्तिः, आपत्तिमग्रे दर्शयति। तन्नामिकाणं बाधित्वा, नाम वृद्धाभ्यो नदीमानुषीभ्यस्तन्नामिकाभ्यः इत्यनेन यः विधीयते अण्, तमणं बाधित्वा द्व्यचः इति ढक् प्रसङ्गात् इति। द्व्यचः इत्यनेन ढक् स्यात्, ढक् यदि स्यात् तर्हि तु पार्थः इति प्रयोगः न स्यात्, अपि तु पार्थेयः इति खलु प्रयोक्तव्यं। तर्हि पार्थ इति कुतः। महाभारते भूयान् प्रयोगः लभ्यते। श्रीकृष्णस्तु तावत् अर्जुनं पार्थ पार्थ एवं रीत्या आह्वयति। तर्हि तत्र उपायः उच्यते तस्य प्रयोगस्य साधनाय। सः कोऽयमुपायः इति चेत् तत् पश्यन्तु। पार्थ इत्यत्रेति मूले पश्यन्तु। पार्थ इत्यत्र तु तस्येदम् इत्यण् इति। तत्र तु तस्येदम् इत्यनेन सूत्रेण अण् इति प्रत्ययः भवति इत्यर्थः। समीचीनम्। अतः पृथायाः अयं कः पुत्रादिकः यः कोऽपि, तत्र तेन अण् प्रत्ययः विधीयते। तत्र तस्यापत्यमिति विवक्षा न क्रियते, तस्येदम् इति विवक्षा क्रियते। अतः यदा पुत्रः यः वर्तते सोऽपि तस्येदम् इत्यनेन तस्यापि निर्वाहः भवितुमर्हति, परन्तु तस्येदम् इत्यनेन एव सिद्धे कुतः
तस्यापत्यम् इत्यादिकं सर्वम् आरभ्यते इति अस्माभिः पूर्वं तत्र आपत्यन्तराणि सम्यक् आलोचितानि सन्ति, आलोडितानि सन्ति। अग्रे इतोपि सः विषयः स्फुटः भविष्यति मूले। कथयति शिवादित्वात् अपत्ये एव अण इत्यन्ये केचन अन्ये प्रकारान्तरेण एतं प्रयोगं साधयन्ति। भट्टोजीदीक्षितेन तु तावत् तस्येदम् इत्यनेन अण उक्तः पार्थः पृथायाः अयम् इत्यस्मिन् अर्थे पार्थ इति रूपं साधितं। केचन तु जनाः तत्र शिवादिगणस्य आकृतिगणत्वात् तद्गणे अस्य शब्दस्य अन्तर्भावं कुर्वन्ति। कस्य? पृथा इति शब्दस्य अन्तर्भावं कुर्वन्ति। ततः अत्र अणप्रत्ययं कृत्वा पार्थः इति प्रयोगः साध्यते। पृथा अण आदिवृद्धिः सा च रपरस्सती प्रवर्तते। प आर् था भत्वात् आलोपः प आर् थ पार्थ सुप्रत्ययः सस्यऋत्वे विसर्गस्यते पार्थ इति प्रयोगः भवति सिद्धः। समीचीनम्। भवतु। इदानीं एतावान् विशेषः एव अस्मिन् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं साक्षात् अग्रिममेव सूत्रं भवति। इतश्चानीयः इति सूत्रस्य पदच्छेदं पश्यामः। इतः इति पञ्चमी विभक्तेः एकवचनान्तः प्रयोगः भवति। तदनन्तरं च इति अव्ययपदं भवति। अनीयः इति अपि अनीय इति शब्दस्य पञ्चमी विभक्तेः एकवचनान्तं रूपं भवति। समीचीनम्। अनीयः इति इत्यत्र विग्रहः ज्ञातव्यः। न इय अनीय तस्मात् अनीयः एवं रीत्या। अथवा न विहितः इय यस्मात् सः अनीय तस्मात् अनीयः। न इय अनीय इत्येव विग्रहः वस्तुतः युज्यते। समीचीनम्। तत्र नै तत्पुरुषसमासः एवं खलु। क्व अनीयः इत्यत्र भवतु। तत्र अनुवर्तनं द्रष्टव्यं। स्त्रीभ्यो ढक् इत्यतः ढक् अनुवर्तते। समर्थानां प्रथमाद्वा तत्र प्रत्ययः परश्च इत्यादिकं सर्वमपि अत्र लभ्यते। तद्धिताः एते अधिकाराः सर्वे सन्ति। कथयति अस्त्रीप्रत्ययान्तार्थम् इदम् इति व्याख्याता कथयति। नाम यः शब्दः स्त्रीप्रत्ययान्तः नास्ति तस्मादपि ढक् भवतु तदर्थमिदं सूत्रं। परन्तु तादृशाः सर्वे न, केचनैव परिगणिताः इत्यर्थः। तत्र दुलिः निधिश्च कश्चित् मूले उदाहरणं दत्तं खलु। दुलिः निधिः इति तत्तु पश्चात् द्रक्ष्यामः। आदौ मूले सूत्रार्थोऽपि यः चर्चितः तं सूत्रार्थमपि सकृत् पश्यामः। समीचीनं। स च सूत्रार्थः कथमुक्तः तत् पश्यन्तु। इकारान्तात् द्व्यचः नाम कीदृशः शब्दः अपेक्षितः? इकारान्तः शब्दः अपेक्षितः। स च पुनः कीदृशः अपेक्षितः? द्व्यजेव अपेक्षितः। कुतः? यतः द्व्यचः इति सूत्रमपि प्रकृते अनुवर्तते इति न विस्मर्तव्यम्। समीचीनं। तर्हि इकारान्तः यः वर्तते द्व्यच् तस्मात्
अपत्ये ढक् स्यात्, तस्मात् अपत्यार्थे विवक्षिते ढक् इति प्रत्ययः भवति इति सूत्रस्य अर्थः। परन्तु कश्चन निषेधोऽपि तत्र सूत्रे उक्तः, तदपि पश्यन्तु। सः निषेधः कः इति चेत् अनियः, अतः अग्रे कथयति न तु इयन्तात्, परन्तु इयन्तात् एवं न भवति। नाम इय प्रत्ययः यस्य अन्ते वर्तते तस्मात् इदं न भवति। नाम तस्मात् तादृशात् द्व्यचः तादृशात् द्व्यचः इकारान्तात्, कीदृशः सः द्व्यचः? इकारान्तः। तादृशात् द्व्यचः तत्र ढक् प्रत्ययः न भवति यदि सः इकारान्तः शब्दः इय प्रत्ययान्तः भवति इत्यर्थः। समीचीनम्। इतोपि विस्तरेण स्पष्टता तु उदाहरणप्रत्युदाहरणेषु भविष्यति। अयं सूत्रार्थः भवतु। प्रथमं तत्र उदाहरणं प्रदत्तम् एतेन। किम् उदाहरणं प्रदत्तम् इति चेत् दौलेयः इति खलु। तत्र व्याख्याता उक्तवान् खलु यत् दुलिः निधिः च कश्चित्, नाम कश्चन वर्तते, तस्य नाम वर्तते दुलिः, अपि च निधिः, एवं रीत्या कस्यचित् नाम तत्र वर्तते। तर्हि दुलेः अपत्यं पुमान् तत्र भवति दौलेयः। दुलि इत्यस्मात् शब्दात् ढक् प्रत्ययः। पश्यन्तु, दुलि इति शब्दं पश्यन्तु, सूत्रार्थस्य या अपेक्षा वर्तते ताम् अपेक्षाम् अपि अत्र पूरयन्तु, एवं किल। तर्हि दुलि शब्दः वर्तते इकारान्तः, अपि च तादृशः सः इकारान्तः वर्तते यत् तस्मिन् अन्ते यः इकारः श्रूयते सः इय प्रत्ययेन न लब्धः वर्तते। दुलि इति शब्दः स्वाभाव्येन अव्युत्पन्नप्रातिपदिकः अथवा प्रकारान्तरेण तत्र अन्येन प्रातिपदिकेन सिद्धः अयं शब्दः। अतः ततः ढक् प्रत्ययः भवति। दुलेः अपत्यं पुमान् दौलेयः इति भवति। दुलिः कः इति यदि अस्माभिः ज्ञातव्यं विशेषेण, तदर्थम् एकवारं कोशोऽपि शक्यः द्रष्टुम्, एवं खलु। मुनिविशेषः कमठ्यां स्त्री, अस्तु, तत्र दोलति इति दुलिः इगुपधात् कित्, तत्र मुनिविशेषार्थे अयं शब्दः कोशे व्युत्पादितः वर्तते। अतः किञ्च पश्यन्तु, तत्र दुलि इत्यस्मात् शब्दात् ढकि सति आदिवृद्धिः भवति, इकारस्य लोपः भवति, आदौ ए आदेशः, तदनन्तरम् इकारस्य लोपः। अतः दौलेयः इति रूपं सिद्ध्यति। एवमेव निधि इति शब्दः वर्तते। दुलि शब्दः दृष्टः अस्माभिः, सः तत्र औणादिकः इन् इति प्रत्ययः भवति, इय इति प्रत्ययः नास्ति इति स्मर्तव्यम्। एवमेव अग्रिमः शब्दः कः? निधि इति शब्दः। निधि इति शब्दः अपि इय प्रत्ययान्तः नास्ति, तत्र कि इति प्रत्ययः वर्तते। सूत्रम् अस्ति तत्र उपसर्गे घोः किः इत्यनेन कि प्रत्ययः तत्र भवति। अतः कि प्रत्ययान्तत्वात् तत्र इकारान्तता तस्य अस्ति, इय प्रत्ययान्तता तु नास्ति। अतः तस्मात् अपत्यार्थे ढक् प्रत्ययः भवति। अतः निधेः अपत्यं पुमान् नैधेयः इति, निधिशब्दोऽपि पुल्लिङ्गे भवति। अतः तस्मात् नैधेयः इति प्रयोगः ढकि सति सिद्ध्यति। आदिवृद्धिः ढकि एयादेशः इकारलोपः इत्यादि विधानं सर्वं पूर्ववत् अत्र ज्ञातव्यम्। समीचीनम्। अग्रिमः प्रयोगः प्रदत्तः मूले आत्रेयः इति पश्यन्तु। अत्रिः प्रसिद्धः, नाम कश्चन ऋषिविशेषः, यस्य विषये पूर्वमपि चर्चा कृता अस्माभिः, सः प्रसिद्धः वर्तते। सः अत्रि इति शब्दः अपि
तत्र इयप्रत्ययान्तः नास्ति। तत्र अद् इति धातोः त्रिन् प्रत्ययः भवति। तत्र पुनश्च औणादिकप्रत्यये सति नाम इय भिन्ने प्रत्यये सति तस्य सिद्धिः जायते। कथञ्चित् तत्र इय इति प्रत्ययस्तु नास्ति। अत्ति स्म एकगण्डूषेणैव सर्वम् एव गङ्गाजलम् एवं रीत्या तत्र व्युत्पत्तिः शब्दकल्पद्रुमे प्रदर्शिता वर्तते। एवं खलु? अतः अत्रि इति शब्दोऽपि इयप्रत्ययान्तः नास्ति इति कृत्वा अत्रेः अपत्यं पुमान् इत्यस्मिन् अर्थे ढकि सति आत्रेयः इति प्रयोगः ज्ञातव्यः इत्यर्थः। समीचीनम्। ततः अग्रे व्याख्याता किमपि कथयति तत् पश्यामः। परत्वात् अयं ऋष्यणमपि बाधते इति भावः। सर्वेपि ऋषयः एते। दुलिः निधिः अत्रिः। अतः निधिः ऋषिः अस्ति वा न वा इति तु एकवारं द्रष्टव्यम्, ऐतिह्यं द्रष्टव्यं। सम्पदर्थे अपि निधिशब्दः प्रयुज्यते, परन्तु दुलिशब्दः तु अत्र्यर्थे दुलिशब्दस्तु ऋष्यर्थे पठितः। अत्रिशब्दोऽपि ऋष्यर्थे प्रसिद्धः एव। एवं खलु? आम्। तर्हि किं कथयति? परत्वात् अयम्, अयं नाम अयं ढक् इत्यर्थः। ढक् इति प्रत्ययः। अयं ऋष्यणम् अपि बाधते इति भावः। नाम ऋष्यन् ढक् वृष्णुगुरुभ्यश्च इति सूत्रं पठितं खलु? तमणमपि प्रबाध्य प्रतिष्ठते इति अत्र भावः इति अर्थः वर्तते इत्यर्थः। समीचीनम्। ततः एतावानेव विशेषः एतत् सूत्रगतः वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रति प्रविशामः। साक्षात् अष्टाध्याय्याम् अग्रिमं सूत्रं भवति अत्रापि च शुभ्रादिभ्यश्च इति। शुभ्रादिभ्यः इति एकं पदं पञ्चमी विभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति। शुभ्रः आदिः येषां ते शुभ्रादयः तेभ्यः शुभ्रादिभ्यः बहुव्रीहिसमासो भवति। तत्र च इति अव्ययपदं भवति। स्त्रीभ्यो ढक् इत्यतः ढकायाति तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। एते सर्वेपि अत्र लभ्यन्ते अधिकाराः। मित्राणि, शुभ्रादिः कश्चन गणः। अतः अस्माकं परम्परानुसारेण वयम् इदानीं पठितान् शब्दान् सकृत् शृणुमः, पठामः वा। अवधानेन शृणुमः। शुभ्र, विष्ट, पुरा, विष्टपुर, ब्रह्मकृत, शतद्वार, शलाथल, शलाकाभ्रू, लेखाभ्रू, लेखाभ्र, विकसा, विकास, रोहिणी, रुक्मिणी, धर्मिणी, दिश, शालूक, अजबस्ति, शकन्धि, विमातृ, विधवा, शुक, विष, देवतर, शकुनि, शुक्र, उग्र, ज्ञातल, शतल, बन्धकी, सृकण्डु, विस्त्री, अतिथि, गोदन्त, कुशाम्ब, मकष्टु, शाताहर, पवष्टुरिक, सुनामन्, लक्ष्मणश्यामयोर्वासिष्ठे इति एकं गणसूत्रम्। ततः गोधा, कृकलास, अणीब, प्रवाहण, भरत, भारत, भरम, भृकण्डु, कर्पूर, इतर, अन्यतर, आलीढ, मुदन्त, सुदक्ष, सुवक्षस्, सुदामन्, कद्रु, तुद, अकषाय, कुमारिका, कुठारिका, किशोरिका, अम्बिका, जिह्माशिन्, परिधि, वायुदत्त, शकल, शलाका, खडूर,
कुबेरिका अशोका गन्धपिङ्गला खडोन्मत्ता अनुदृष्टि जरतिन् बलिवर्दिन् विग्र वीज जीव श्वन् अश्मन् अश्व अजिर इति शुभ्रादिः इति आकृतिगणः शुभ्रादिगणः आकृतिगणः वर्तते। समीचीनम्, अस्तु भवतु। शुभ्रादिगणे पठिताः शब्दाः अपि अस्माभिः एकवारं स्मृताः। किं कथयति व्याख्याता? शेषपूरणम् इयाद्यपवादः मूले पश्यन्तु। ढक् स्यात् नाम शेषपूरणेन सूत्रार्थः पूर्यते। नाम शुभ्रादिगणे पठितेभ्यः शब्देभ्यः ढक् इति प्रत्ययः भवति इत्यर्थः। इयाद्यपवादः नाम इयादीनां प्रत्ययानाम् अयम् अपवादो वर्तते। कः? अयं ढक् शुभ्रादि ढक् इत्यर्थः। शुभ्रादिभ्यः विहितः ढक् इत्यर्थः। शुभ्रस्य अपत्यमिति मूले उक्तं खलु। शुभ्रस्य अपत्यं शौभ्रेयः। कथयति अस्त्रीत्वात् अप्राप्तौ ढगिति भावः। नाम शुभ्रायाः अपत्यं तु शुभ्रायाः अपत्यम् इत्यस्मिन् अर्थे तु स्त्रीभ्यो ढगित्यनेनैव ढक् सिद्ध्यति, परन्तु तत्र शुभ्रस्य अपत्यं पुंलिङ्गे विद्यमानः यः कश्चन शुभ्रः तस्य अपत्यं शौभ्रेयः इति अपेक्षितम्। अतः तत्र शुभ्रशब्दात् ढक् प्रत्ययः विहितः। एवमेव गणे अन्येपि ये शब्दाः पठिताः तान् शब्दानादायपि ढक् प्रत्ययं वयं कर्तुं शक्नुमः, कुर्वन्तः रूपाणां सिद्धिं कर्तुं शक्नुमः। यथा विष्टशब्दात् वैष्टेयः, पुरशब्दात् पौरेयः, वैष्टपुर इत्यस्मात् वैष्टपौरेयः उभयपदवृद्धिः भवति वा इति द्रष्टव्यं। विष्टपुर इत्यत्र ब्राह्मकृतेयः, शातद्वारेयः, शालाथलेयः, एवं रीत्या आजिरेयः, गौधेय, शकलेय, रोहिणी इति शब्दोऽपि अस्ति गणे। अहं विशिष्टान् एव पश्यन् अस्मि। यद्यपि गणपाठवेलायाम् एवं ज्ञायते यत् तादृशाः शब्दाः ये अद्यावधि न श्रुताः तादृशाः अपि द्रष्टुं लभ्यन्ते। अतः अवश्यं गणपाठः पठनीयः। रोहिणी शब्दः अस्ति, अतः रौहिणेयः इति प्रयोगः। रुक्मिणी अपि अस्ति, रौक्मिणेयः, धार्मिणेयः। एवं रीत्या विशिष्टाः शब्दाः वर्तन्ते गणे। भवतु इति एतावानेव विशेषः एतत् सूत्रे वर्तते। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। अग्रिमं सूत्रं भवति तत्र एवं विकर्णकुशीतकात् काश्यपे इति पदपरिचयं प्राप्नुमः सर्वादौ। विकर्णकुशीतकात् पञ्चमी विभक्तेः एकवचनं वर्तते। काश्यपे सप्तमी विभक्तेः एकवचनं वर्तते। विकर्णश्च कुशीतकश्च विकर्णकुशीतकं समाहारद्वन्द्वः आश्रितः सूत्रकारेण। तस्मात् विकर्णकुशीतकात् समीचीनम्। स्त्रीभ्यो ढक् इत्यतः ढक्, तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। एतत् सर्वमपि लभ्यते अनुवर्तनेन। समीचीनं। व्याख्याता किं कथयति तत् पश्यामः। अपत्ये ढगिति मूले उक्तम्। अपत्ये ढक् अर्थात् अग्रे कथयति व्याख्याता शेषपूरणं नाम शेषपूर्णमिदं नाम अपेक्षितम् अंशम् एव सूत्रेण सह योजयित्वा सूत्रार्थं कथयति इत्यर्थः। अर्थात् काश्यपवंशार्थे अथवा काश्यपार्थे गम्यमाने विकर्णशब्दात् कुशीतकशब्दात् च ढक् इति प्रत्ययो भवति इत्यर्थः। तत्र अग्रे कथयति व्याख्यातारं पश्यन्तु। काश्यप
एव इति नियमार्थं नाम काश्यपे एव नाम काश्यपार्थे एव इति नियमार्थं शुभ्रादिभ्यः पृथक् पाठः नाम शुभ्रादिगणे अनयोः शब्दयोः पाठः न कृतः परन्तु पृथक्तया सूत्रं रचितम्। अतः तत्र विकरणस्य अपत्यं पुमान् काश्यपः वैकरणेयः। ढक् भवति आदिवृद्धिः अन्यत् कार्यं भवन्तः जानन्ति। तत्र कुशीतकस्य अपत्यं पुमान् काश्यपः कौशीतकेयः इति प्रयोगः भवति ढकि सति। कुशीतकशब्दात् ढक् प्रत्ययः अन्यत् कार्यं भवन्तः जानन्ति एव। अन्यो वैकरणिः कौशीतकिः एवं खलु। नाम काश्यपात् अन्यः अर्थः नाम कश्यपवंश्यः यदि न विवक्षितः तर्हि तु ढक् न अपि तु अदन्तत्वात् अत इय इत्यनेन इय प्रत्ययः एव भवति। अतः यः काश्यपः नास्ति कश्यपवंश्यः नास्ति तत्र वैकरणिः विकरणस्य अपत्यं पुमान् वैकरणिः इत्येव प्रयोगः। कुशीतकस्य अपत्यं पुमान् कौशीतकिः इत्येव प्रयोगः इत्यर्थः। समीचीनम् इति एतावान् एव विशेषः अस्मिन् सूत्रे वर्तते। समीचीनम्। आम्, इदानीं वयम् अग्रिमं सूत्रं प्रति स्मः गच्छन्तः। अग्रिमं सूत्रं भवति एवं भ्रुवो वुक्च इति। पदच्छेदः भ्रुवः इति भ्रू इति शब्दस्य षष्ठीविभक्तेः एकवचनं भवति। वुक् इति विधीयमानं प्रथमान्तं च इति अव्ययपदं। तत्र स्त्रीभ्यो ढक् इत्यस्मात् ढगित्यनुवर्तते। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लभ्यते। एवं खलु। किं कथयति व्याख्याता? तत्र मूलमपि पश्यामः। तत्र शेषपूरणेन सूत्रार्थः उक्तः। चाढक् नाम च ग्रहणात् ढकः लाभः भवति इति। सूत्रार्थस्तु ज्ञेयः। स च उच्यते व्याख्यात्र। किं कथयति? भ्रूशब्दात् अपत्ये नाम भ्रू इत्यस्मात् शब्दात् अपत्यार्थे ढक् स्यात्। ढक् इति प्रत्ययः भवति। किञ्च अन्यत् कार्यं किं क्रियते तेन सूत्रेण? प्रकृतेर्वुगागमश्च। एवं खलु। नाम प्रकृतिः या वर्तते नाम यस्मात् शब्दात् प्रत्ययः कृतः तस्य शब्दस्य अथवा तस्याः प्रकृतेः वुगागमोऽपि भवति। वुक् कित् व इति अवशिष्यते। स च कित्वात् यस्य उक्तः तस्य अन्तावयवः भवति आद्यन्तौ टकितौ इति परिभाषायाः उपस्थित्या। तदेव कथयति अग्रे। वुकि ककारः इत् उकारः उच्चारणार्थः कित्वात् अन्तावयवः इत्युच्यते। एवं खलु। अतः प्रयोगः साधनीयः। तत्र अस्माभिः भ्रौवेयः। भ्रौवेयः इत्यस्य रूपसिद्धिः इत्थमुच्यते। भ्रूर्नाम काचित् वर्तते तस्याः नाम भ्रूः इति। तस्याः अपत्यम् इति विग्रहः। तर्हि भ्रुवः अपत्यम् इत्यस्मिन् अर्थे ढक् प्रत्ययः। भ्रू ढक् कथयति अग्रे। ढकि एयादेशे भ्रू एया प्रकृतेर्वुकि नाम प्रकृतिः या वर्तते भ्रू तस्याः वुगागमः। भ्रू व एय आदिवृद्धिः भ्रौ व एय भ्रौ एय भ्रौवेय सुप्रत्ययः सस्य ऋत्वे सर्गे सस्य ऋत्वे विसर्गे सति भ्रौवेयः इति प्रयोगः भवति सिद्धः। समीचीनम्। अग्रे कथयति वुगभावे तु नाम वुक् इत्यस्य अभावे तु ऊकारस्य वृद्धौ
नाम यदि वुक् न क्रियेत, वुगागमः यदि न स्यात्, तर्हि ऊकारस्य वृद्धौ आवादेशे भ्रौ एय इत्यवस्थायां कथयति एषः। नाम वुक् तु तर्हि नास्ति, अतः आवादेशे भ्रावेय इति स्यात्, नाम भ्रावेय इति अनिष्टः प्रयोगः स्यात्, यस्तु तत्र नापेक्षितः इत्यर्थः। समीचीनम्। इति एतावान् विशेषः तत्र अस्मिन् प्रयोगे वर्तते। अधुना ग्रन्थकारः तत्र आदिवृद्धिसम्बद्धं प्रकरणं प्रविशति पुनः। तत्र आदिवृद्धिविधानं तावत् अस्माभिः एतावता पठितं वर्तते। तत्र सप्तमाध्यायस्य द्वितीये पादे अन्ते मृजेर्वृद्धिः इत्यतः वृद्धिः इति अनुवर्तते। ततः अस्मिन् तद्धितप्रकरणे तावत् अस्माभिः विशेषेण तद्धितेष्वचामादे किति च एवं रीत्या पठितं खलु। तत्र पुनः ततः अग्रिमं पादं यदा वयं प्रविशामः, नाम तृतीयं पादं यदि पश्यामः, तर्हि तत्र क्वचित् आदिवृद्धिः, क्वचित् पूर्वपदवृद्धिः, क्वचित् उत्तरपदवृद्धिः, क्वचित् उभयपदवृद्धिः, एवं रीत्या वृद्धयः उक्ताः वर्तन्ते। क्वचित् वृद्धीनां निषेधोऽपि वर्तते, यथा नञ्यवाभ्यां पदान्ताभ्यां पूर्वौ तुताभ्यामैच् इति खलु पठितं। तत्रैव तत्र उत्तरपदस्य नित्यतया वृद्धिः भवतु एतदर्थं, पूर्वपदस्य तु विकल्पेन वृद्धिः भवतु एतदर्थमपि कानिचन सूत्राणि वर्तन्ते। अवगतं खलु किं मया उच्यमानं वर्तते। कश्चन शब्दः, सः शब्दः समासशब्दः, समस्तशब्दः, अर्थात् तत्र पूर्वपदमपि वर्तते, उत्तरपदमपि वर्तते। तादृशात् समस्तपदात् कश्चन प्रत्ययः विधीयते। प्रकृते ढकः प्रसङ्गः अस्ति, अतः ढ प्रत्ययः अत्र विधास्यते। उदाहरणम् अस्माभिः अग्रे साधयिष्यते। प्रवाहणेयः, प्रावाहणेयः, प्रवाहणेयः इति विकल्पेन रूपद्वयं साधयिष्यते। तस्मिन् उदाहरणे अवधानेन शृण्वन्तु। तत्र उत्तरपदस्य यः आद्यः अच् वर्तते, नाम पूर्वोत्तरपदे भवतः तत्र उत्तरपदं यद् वर्तते, तस्य उत्तरपदस्य प्रथमः यः अच्, तस्य नित्यतया वृद्धिः भवतु। पूर्वपदं यद् वर्तते, तस्य पूर्वपदस्य तु विकल्पेन वृद्धिः भवतु। एतदर्थम् अस्माभिः अग्रिमं सूत्रमिदानीं पठ्यमानं वर्तते। अतः वयं तद्धितप्रत्ययसम्बन्धिनीं वृद्धिं पठितुम् इदानीं सप्तमाध्याये पुनः प्रविशन्तः स्मः। समीचीनम्। अतः आयान्तु सप्तमः अध्यायः वर्तते, तृतीयः पादः वर्तते, अष्टाविंशञ्च तत्र सूत्रं वर्तते। सूत्रमित्थं भवति प्रवाहणस्य ढे। समीचीनम्। तत्र प्रवाहणस्य इति पदच्छेदं सर्वादौ पश्यामः। प्रवाहणस्य इति षष्ठीविभक्तेः एकवचनं वर्तते। ढे इति सप्तमीविभक्तेः एकवचनं वर्तते। समीचीनम्। तत्र अनुवर्तनं कस्य कस्य भवति, तत्रत्या अष्टाध्यायी भवतां पुरतः भवेत्, अथवा सामान्येन क्रमः बुद्धौ स्यात्। तत्र नैवाभ्यां पदान्ताभ्यां पूर्वस्य ताभ्यामैच्, ततः पूर्वस्य तु इति अनुवर्तते, वा इत्यपि अनुवर्तते। एवं खलु। तत्र वा इति कुतः अनुवर्तते तत्सर्वं कथयिष्यति एषः। पश्यन्तु, व्याख्यातारम् अनुसरन्तु। पदपरिचयः प्राप्तः खलु। प्रवाहणस्य इति षष्ठीविभक्तेः एकवचनं, ढे इति सप्तम्यन्तं वर्तते। व्याख्यातारं पश्यन्तु। उत्तरपदस्य इत्यधिकृतं, तस्मिन्नेव पादे तत्रैव
पूर्वं गच्छामः यदि उत्तरपदस्य इति अधिकारः आरब्धः वर्तते। समीचीनम्। अग्रे कथयति तद्धितेषु जामादेः इत्यतः अचाम् आदेः इत्यनुवर्तते। अचाम् इत्यपि अनुवर्तते, आदेः इत्यपि अनुवर्तते। समीचीनम्। गते पादे अर्थात् द्वितीये पादे सप्तमाध्यायस्य सूत्रं पठितं मृजेर्वृद्धिः, ततः वृद्धिः इति अनुवर्तते। समीचीनम्। पूर्वमेव सूत्रम्, इतः पूर्वं सूत्रं पठितम् अर्धात् परिमाणस्य पूर्वस्य तु वा इत्यतः पूर्वस्य वा इति अनुवर्तते। नाम तथा पूर्वस्य अपि च वा इति अनुवर्तते इत्यर्थः। तर्हि तु इति कुतः अनुवृत्तं तद्द्रष्टव्यम्। तु इत्यस्य अनुवर्तनमपि दर्शयति वृत्तिकारः। अत्रापि सूत्रे वर्तते पूर्वपदस्य तु वा इति। अस्मादेव खलु सूत्रात् इदमेव खलु सूत्रं वर्तते किम् अर्धात् परिमाणस्य पूर्वस्य तु वा, ततः एव पूर्वस्य तु वा एतत् पदत्रयम् अनुवर्तते। मया पूर्वमुक्तं किमुक्तं यत् नैवाभ्यां पदान्ताभ्यां पूर्वस्य तुदाभ्याम् इति न, ततः न, सः तु विषयः अस्ति, अस्मिन्नेव पादे अस्ति, परन्तु इतोपि पूर्वं वर्तते तत्। अतः अर्धात् परिमाणस्य पूर्वस्य तु वा इति यद्व्याख्याता कथयन्नस्ति तस्मादेव सूत्रात् प्रकृते पूर्वस्य तु वा इति पदत्रयम् अनुवर्तते। समीचीनम्। तदाह इति कथयति, नाम सूत्रार्थं कथयति इति। प्रवाहणशब्दस्य इति मूले पश्यन्तु। प्रवाहणशब्दस्य उत्तरपदस्य अचाम् आदेः अचः वृद्धिः, पूर्वस्य तु वा, नाम पूर्वपदं यद् वर्तते तस्य तु विकल्पेन वृद्धिः। कदा? ढे परे, यदा ढप् प्रत्ययः परतः भवति तदा। अत्र प्रवाहण इति शब्दः वर्तते, तस्य च शब्दस्य निर्माणं तत्र पदद्वयेन निर्मितं, पदद्वयेन जातं वर्तते। अत्र पूर्वपदं भवति प्र, ततः उत्तरपदं भवति वाहन इति। तत्र प्रपूर्वकात् णिजन्तात् वः धातोः कृत्यलुटो बहुलम् इत्यनेन कर्तृर्थे ल्युट् प्रत्ययः भवति। कुगतिप्रादयः इत्यनेन प्रादिसमासो भवति। किञ्च तत्र णेरविभाषा इत्यनेन णत्वं भवति। समीचीनं। प्रवाहण इति रूपं सिद्धं भवति। तत्र पूर्वपदं भवति प्र, उत्तरपदं च भवति वाहन इति। सूत्रार्थं पश्यन्तु पुनः। प्रवाहणशब्दस्य, नाम प्रवाहण यः शब्दः अस्माभिः साधितः, यत्र पूर्वपदं प्र वर्तते, उत्तरपदं च वाहन इति वर्तते, तस्य शब्दस्य उत्तरपदस्य अचाम् आदेः अचः वृद्धिः। उत्तरपदं किं वर्तते? वाहन। तस्य आदिः अचकः वर्तते, नाम तत्र त्रयः अचः वर्तन्ते। वा इत्यत्र आ, ह इत्यत्र अ, ण इत्यत्र पुनः अ। तत्र आदिः अचकः आ, आदेः अचः वृद्धिः भवति। पूर्वपदस्य तु वा, नाम आदिः यः अच् अस्ति तस्य तु नित्यतया वृद्धिरेव भवति। समीचीनं। पूर्वपदस्य तु वा, अपि च पूर्वपदं यद् वर्तते प्र इति, तस्य तु विकल्पेन वृद्धिः भवति। उत्तमं। कदा? ढे परे, नाम ढप् प्रत्ययः यदा परतः भवति इत्यर्थः। समीचीनम्। इति सूत्रार्थः। उदाहरणद्वयं तत्र साधनीयं वर्तते। प्रवाहणस्य अपत्यम् इत्यस्मिन् अर्थे प्रावाहणेयः इत्यपि प्रवाहणेयः इत्यपि। समीचीनं। कथयति अग्रे। शुभ्रादित्वात् ढकि, नाम शुभ्रादिगणे अयं शब्दः मन्यते, पठ्यते, ततः ढक् प्रत्ययः भवति। का स्थितिः? प्रवाहण ढक्। समीचीनं। प्रवाहण ढक् इत्यवस्थायां
कथयति अग्रे व्याख्यातारं पश्यन्तु। पूर्वपदस्य पाक्षिकी आदिवृद्धिः। पूर्वपदः कः? प्रा। तस्मिन् आदिः अच् कः इति चेत् प्र इत्यत्र विद्यमानः अ एव आदिः अच् वर्तते आद्यन्तपदे कस्मिन् इति न्यायात्। समीचीनं। तर्हि पूर्वपदस्य पाक्षिकी वृद्धिः नाम एकस्मिन् पक्षे वृद्धिः भविष्यति तस्य अपरस्मिन् पक्षे न भविष्यति। समीचीनम्। उत्तरपदस्य नित्यं नाम नित्यतया वृद्धिः भविष्यति उत्तरपदस्य। तर्हि उत्तरपदं किं? वाहण। तत्र च आद्यः अच् कः इति चेत् आ, तस्य नित्यतया वृद्धिः भविष्यति। एषा च वृद्धिः पर्जन्यवल्लक्षणप्रवृत्त्या प्रवर्तते। कुतः? यतः प्रवाहण इत्यत्र उत्तरपदं यद् वर्तते वाहण इति, तत्र आद्यः अच् आदौ एव वृद्धिवर्णः एव खलु वर्तते। कः सः? आ इति। सः आदौ एव तस्य वृद्धिवर्णत्वं पूर्वमेव खलु वर्तते, वा न वा? अतः तत्र पर्जन्यवल्लक्षणप्रवृत्त्या वृद्धिविधानं भवति इति। तर्हि तत्र जिज्ञासा स्यात् भवतां मनस्सु, यद्भोः आदौ एव तत्र वृद्धिः अस्ति खलु प्रवाहणशब्दे, तर्हि आदौ एव तस्य वृद्धिवर्णस्य वृद्धिविधानं कुतः? व्यर्थं खलु। तस्य वृद्धिवर्णस्य पुनः वृद्धिविधानं पर्जन्यवल्लक्षणप्रवृत्त्या वा सा वृद्धिः स्यात्। कुतः? वस्तुतः पर्जन्यवल्लक्षणप्रवृत्तिः अत्र नास्ति। मया कश्चन पक्षः उक्तः, सः पक्षः असङ्गतः। पर्जन्यवल्लक्षणप्रवृत्तिः तु तदा वक्तुं शक्यते स्म यदि एषा वृद्धिः अन्यत्रापि स्यात्, परन्तु एषा वृद्धिः अन्यत्र तु न उच्यमाना वर्तते। एषा वृद्धिः तु वाहनशब्दविषये एव उच्यमाना वर्तते। प्रवाहणस्य ढे साक्षात् उच्यते। तर्हि पर्जन्यवल्लक्षणप्रवृत्तिमादाय एषा वृद्धिः प्रवृत्ता इति यद् मया उक्तं तद् असङ्गतम्। अस्तु, उक्तं, तस्य परिष्कारः अपि कृतः, वा न वा? यथा अन्यत्रापि एषा वृद्धिः यद्यभविष्यत् तर्हि पर्जन्यवल्लक्षणप्रवृत्ति द्वारा एषा वृद्धिः प्रवृत्ता इति वक्तुं शक्यते स्म। भवतु, परन्तु जिज्ञासा तु अस्ति का? भिन्ना एव सा। का? भोः आदौ एव वृद्धिवर्णः एषः आ, तस्य पुनः नित्यवृद्धिविधानं कुतः? नित्यं वृद्धिविधानं कुतः? एवं खलु। तत्र मूले तु नोक्तं, व्याख्यात्रास्ति उच्यमानम्। उत्तरपदे आकारस्य वृद्धेः फलं तु प्रवाहणे ईभार्यः इत्यत्र वृद्धिनिमित्तस्य च सूत्रं पठितमस्ति अस्माभिः, भवन्तः स्मरेयुः बहुव्रीहिप्रकरणे। वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इति सूत्रम्। इति पुंवत्वप्रतिषेधः एव इति। अतः तस्य वृद्धिविधानमत्र उक्तं वर्तते। भवन्तः बहुव्रीहिसमासप्रकरणं गत्वा पठितं तत्सूत्रं सकृदितोपि पश्यन्ति यदि स्पष्टता भवति। किं तत्रोक्तं? वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे। कः सूत्रार्थः? वृद्धिशब्देन विहिता या वृद्धिः, एवं खलु। तद्धेतुः यः तद्धितः अरक्तविकारार्थः तदन्ता स्त्री न पुंवत्, नाम पुंवद्भावं न प्राप्नोति। स्रौघ्नी भार्या यस्य सः स्रौघ्नी भार्यः इत्येव भवति। स्रौघ्नभार्यः इति न भवति। एवमेव प्रकृते अपि प्रवाहण इत्यत्र सत्यं वा शब्दः वृद्धिसंज्ञकः, परन्तु वृद्धिनिमित्तत्वं भवतु तस्य उत्तरपदस्य इति कृत्वा अत्र वृद्धिविधानम् उक्तं ढकि सति। तस्य फलं वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इत्यनेन सूत्रेण प्राप्यमाणः यः पुंवद्भावः, एवं खलु। स्त्रियाः पुंवद्भाषितुं सकादनौ समानाधिकरणे स्त्रियामपूर्णी प्रियादिषु इति पठितमेव खलु प्रकरणं समग्रम्। अतः तेन पुंवद्भावस्य प्रतिषेधः अत्र भवतु इति प्रयोजनम् अत्र वृद्धेः विधानस्य वर्तते। यदि नित्यस्य वृद्धेः विधानम् अत्र उत्तरपदस्य नोच्येत, उत्तरपदस्य आद्यस्य अचः नोच्येत, तर्हि प्रवाहणे ईभार्यः इत्यादिषु प्रयोगेषु
पुंवद्भावः यः प्राप्तः तस्य पुंवद्भावस्य वृद्धिनिमित्तस्य च तद्धितस्य रक्तविकारे इत्यनेन सूत्रेण निषेधः न स्यात्। प्रवाहणेयभार्यः इति निष्ठः प्रयोगः स्यात्। प्रयोगस्तु अपेक्षितः प्रवाहणेयी भार्यः इति। अतः एतदर्थम् अत्र अतीव विचिन्त्य सूत्रकारेण उत्तरपदस्य नित्यतया वृद्धिः उक्ता वर्तते इति मिथः सूत्राणां सम्बन्धः अस्माभिः ज्ञातव्यः। समीचीनम्। एवञ्च अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अपत्याधिकारप्रकरणस्य अयं 24 पाठः समाप्तिं गतः। अग्रिमे पाठे अग्रिमं सूत्रमादाय उपस्थिताः भवामः। अत्रैव अस्माभिः उपसंहारः क्रियते। नमः सर्वेभ्यः श्रोतृभ्यः। मङ्गलं कृतं खलु? मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।